ಅನಾದಿನಿಧನಂ ದೇವಂ ಜಗತ್ಕಾರಣಮೀಶ್ವರಂ ಪ್ರಪದ್ಯೆ ಸತ್ಯಸಂಕಲ್ಪಂ ನಿತ್ಯವಿಜ್ಞಾನವಿಗ್ರಹಂ. ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಅತ್ರ ಸಮುಪಸ್ಥಿತೇಭ್ಯಃ ಸರ್ವೇಭ್ಯಃ ವಿದ್ವದ್ಭ್ಯಃ ಮದೀಯಾನ್ ಪ್ರಣಾಮಾನ್ ಸಮರ್ಪ್ಯ ಕುಸುಮಾಂಜಲಿರೀತ್ಯ ಅನುಪಲಬ್ಧಿ ಪ್ರಮಾಣ ವಿಷಯೇ ಕಾಂಶ್ಚನ ವಿಷಯಾನ್ ಉಪಸ್ಥಾಪಯಿತುಂ ಪ್ರಯತೆ. ಅನುಪಲಬ್ಧಿ ವಿಷಯೇ ತತ್ರ ತತ್ರ ಬಹವಃ ವಿಷಯಾಃ ಆಚಾರ್ಯೈಃ ಪ್ರತಿಪಾದಿತಾಃ एव सन्ति. यतः तृतीयस्तबके आदावेव तत्र अनुपलब्धि विषये महान् विचारः आगतः. तदभावावेदक प्रमाण सद्भावादिति विप्रतिपत्तिः यदा विचारयितुम् आरब्धा तदानीं तु अनुपलब्धिः एव आदौ तत्र उपस्थिता. यतः प्रमाणम् ईश्वरस्य सद्भाव साधकं किमपि प्रमाणं नास्ति. तदपेक्षया ईश्वराभावावेदकं प्रमाणमस्ति इति रीत्या किञ्चिदुक्तं. तत्र योग्यानुपलब्धिः न भवति इति रीत्या तस्य विचारः. तत्र योग्यानुपलब्धिः अपेक्षते, योग्यत्वम् इति किञ्चित् वक्तव्यं, तन्न भवति इत्युक्तं. किन्तु अत्र विवक्षितः अंशः कः अस्ति इत्युक्ते, आचार्यैः यद्यपि तत्र ईश्वरस्य साधनार्थं तत्र तत्र प्रमाणविचारः कृतः, तथापि प्रसङ्गात् प्रमाणस्वरूपमपि किञ्चित् तैः प्रदर्शितमस्ति. नाम इदं प्रमाणं किम् अतिरिक्तं भवति वा न वा इत्यादि विचाराः तत्र प्रसङ्गात् तत्र तत्र विचाराः कृताः वर्तन्ते. तत्रैव एकः विषयः अत्र प्रस्तूयते. एवमस्ति कारिका: प्रतिपत्तेरपारोक्ष्यात् इन्द्रियस्यानुपक्षयात् अज्ञातकरणत्वाच्च भावावेशाच्च चेतसः इति एका कारिका वर्तते. ततः आरभ्य अनुपलब्धिप्रमाणस्य विचारः तत्र क्रियते आचार्यैः. तत्र अनुपलब्धिः ईश्वरबाधिका न भवति इत्युक्त्वा इयम् अनुपलब्धिः अतिरिक्तप्रमाणत्वेन न स्वीक्रियते इत्येवं रीत्या तत्र विचारः आरब्धः. तथा च तत्र चत्वारः हेतवः अनया कारिकया प्रदर्शिताः वर्तन्ते. अभावप्रत्ययः, घटरूपाद्यभावप्रत्ययः इन्द्रियकरणकः, आपरोक्ष्य अथवा अपरोक्षत्वात् रूपादिप्रत्ययवत् इति इदमनुमानं पादिमम् अनुमानम्. तत्र च इदानीम् अपरोक्षत्वं हेतुः. अपरोक्षत्वेन हेतुना इन्द्रियकरणकत्वं साधनीयमस्ति. किन्तु किं भवति इत्युक्ते, अपरोक्षत्वं पक्षे न सिद्धं, न उभयवादिसिद्धं नास्ति. यतः अनुपलब्धिः अतिरिक्तं प्रमाणम् इति यैः अङ्गीक्रियते तैस्तावत् अपरोक्षत्वं नाङ्गीक्रियते, तस्य प्रत्ययस्य अपरोक्षत्वं नाङ्गीक्रियते. अतः उभयवादिसिद्धः अयं हेतुः न भवति. तत्र इदानीं किमुच्यते इत्युक्ते, अपरोक्षत्वं नाम किम् इति जिज्ञासायां विषयेषु अपरोक्षत्वप्रयोजकं ज्ञाने विद्यमानम् अपरोक्षत्वं साक्षात्कारित्वम् इति तैः असकृद्ग्रन्थे एव ज्ञानोल्लेखः. तैः किम् उच्यते? एवम् अपरोक्षत्वम् इन्द्रियकरणत्वं तदेव अहं वक्तुम् आरब्धः. इदानीं विषयेषु अपरोक्षत्वप्रयोजकः कश्चन धर्मः साक्षात्कारित्वं तदेव अपरोक्षत्वम् इत्यनेन अत्र हेतुः प्रदर्शितः. सः इन्द्रियकरणकत्वापेक्षया भिन्नः इत्येव आशयः. विषयेषु अस्ति इन्द्रियकरणकत्वं तु ज्ञानस्य भवति. विषयेषु विद्यमानः यः धर्मः तत् प्रयोजकधर्मः. विषयेषु विद्यमानम् अपरोक्षत्वम् एतत् प्रयुक्तम् इति वक्तव्यम्. विषयता विशेषः साक्षात्कारित्वाख्यो धर्मः. एवमेव तथा नास्ति. साक्षात् करोमीति प्रतीति व्यङ्ग्यः कश्चन धर्मः. प्रतीति
विषयः कश्चन धर्मः अनुव्यवसायेन अस्य साक्षात्कारित्वं निश्चीयते पूर्वोत्पन्नज्ञानस्य साक्षात् करोमि इति एवं। प्रतीत्यभिलप्यः कश्चन धर्मः विषयमवलम्ब्य कश्चन धर्मः विषयमवलम्ब्य वक्तुं शक्यते वा कुतः इत्युक्तौ विषयस्य परोक्षता परोक्षविषयता प्रतिपत्तेरपारोक्ष्यादित्यस्ति किल एवमेव प्रतिपत्तेरपारोक्ष्यादित्येव अस्ति आरम्भः अपारोक्ष्यमिति हेतुः सत्यं तस्य इदानीम् इन्द्रियकरणकत्वापेक्षया वैलक्षण्यम् अवश्यं स्वीकरणीयम् एतादृशरीत्या वैलक्षण्यं वक्तुं शक्यते तत्र एवं भवति अपरोक्षत्वं यदि इन्द्रियकरणकत्वरूपं यदि यदि तथा नोच्यते चेदपि द्वितीयहेतुना तत् समाधानम् अस्त्येव व्यापारव्यवधानतः किञ्च तत्र अन्यदपि उक्तं नाम आचार्यैरेव तत्र द्वितीयहेत्वनुसरणे किञ्चित् बीजम् अन्ते उक्तमस्ति एवमेव तैः ग्रन्थकाराणाम् अयम् आशयः घटादिषु यद् अपरोक्षत्वम् अस्ति तादृश अपरोक्षत्वप्रयोजकः कश्चन धर्मविशेषः ज्ञाने स्वीकरणीयः अत एव घटस्य अपरोक्षत्वं सम्भवति साक्षात् करोमि इति प्रतीति सिद्धः सम्यक् अत्र तु प्रकृते अयमाशयः एतावता इदानीं हेतुः अन्यः साध्यम् अन्यत् इति सिद्धः श्वेता ज्ञानाकरणकं ज्ञानं प्रत्यक्षम् इति तु उदयनाचार्येर्नोक्तं ज्ञानाकरणकं ज्ञानम् इति तु वयम् इति तु तत्त्वचिन्तामणिकारस्य वाक्यं तत् ततः पूर्वं प्रत्यक्षलक्षणे ज्ञानाकरणकत्वं मया कुत्रापि न दृष्टम् अस्तु इदानीं तर्हि उभय न तत्स्थानीय एवं उल्लेखनीयः परन्तु तैः कण्ठतः अनन्तरम् इदानीं पश्यतु ईश्वरः इदानीं सिद्धो वा न वा ईश्वरविषये विप्रतिपत्तिरस्ति पञ्चमस्तबकपर्यन्तं ईश्वरो नास्ति किल इदानीं विचारणार्थं बहवः विषयाः सन्ति अस्तु इदानीम् उभयवादिसिद्धः अयं न हेतुः न भवति इति एवं रीत्या यदा आक्षेपः आगतः तदानीम् एतैः उच्यते एतादृशम् अपरोक्षत्वमपि हेत्वन्तरेण साध्यते पक्षे हेत्वन्तरेण इदानीं साध्यते एवं कथमित्युक्ते एतादृशप्रत्ययः अपरोक्षः अज्ञातकरणकत्वात् तृतीयः एवं नाम अज्ञात इत्युक्ते स्वरूपतः एवमेव सत्यं तथैव सर्वमस्तु तत् तृतीयहेतुः किल प्रथमं व्यापारव्यवधानं तदुच्यते तत्र आदौ इदानीं प्रथमहेतुनिरूपणावसरे अयम् आक्षेपः आगतः इदानीम् उभयादिसिद्धः हेतुः नास्ति इति तदानीम् अज्ञातकरणकत्वेन हेतुना अस्य प्रत्ययस्य अपरोक्षत्वं साधयितुं शक्यते तावता पक्षे हेतुसिद्धिः जाता तथा मूले अस्ति वा एवमेव तथैव अस्ति मूले एवमेव तथैव अस्ति अज्ञातकरणकत्वकम् इति यदि तृतीयहेतुत्वेन यः हेतुः प्रदर्शितः तस्य निरूपणावसरे तथा अधिकः विचारः नास्ति अत्रैव सः विचारः नीतः अतः इदानीं किं जातम् इत्युक्ते अज्ञातकरणकत्वेन हेतुना अपरोक्षत्वं साधयितुं शक्यते तावता हेतुसिद्धिः भवति इति तर्हि अयमाशयः क्वचित् ज्ञानं ज्ञातकरणकं भवति क्वचित् अज्ञातकरणकं भवति तर्हि एवं रीत्या करणभेदेन कार्येषु अपि वैजात्यम् अवश्यं स्वीकरणीयम् इत्यतः अन्यथा व्यवस्था न स्यात् इत्यतः अज्ञातकरणकत्वं यस्य ज्ञानस्य वर्तते तस्य च अवश्यं ज्ञानान्तरापेक्षया वैलक्षण्यं स्वीकरणीयं तस्मात् तस्य अपरोक्षत्वमेव स्वीक्रियते इत्युक्तम् इत्थं तत्र समाधानं तैः कृतम् पुनः तत्र शङ्का भवति अग्रे पुनः शङ्का अस्ति अस्तु अज्ञातकरणकत्वम् अस्य ज्ञानस्य
तथापि अपरोक्षत्वं मास्तु तदपेक्षया अन्यत् किञ्चित् भवतु यतः इदानीं यथा अनुमित्यादिज्ञानानां ज्ञातकरणकत्वं स्वीकुर्मः अज्ञातकरणकमपि इदं ज्ञानं परोक्षं भवतु अतिरिक्तं भवतु इति एवं रीत्या आशङ्कां कृत्वा अन्ते अस्य विचारस्य निगमनम् एवं कुर्वन्ति एवं रीत्या कार्यकारणभावः स्वीक्रियते परोक्षत्वावच्छिन्नं प्रति अज्ञायमान परोक्षत्वावच्छिन्नं प्रति ज्ञानत्वावच्छिन्नं करणम् इत्येव वक्तुं शक्यते तैः किञ्चित् अन्यत् प्रायः तत्र यत्र ज्ञानं करणम् इत्युच्यते तत्र ज्ञातम् इति व्यवहारः तैः क्रियते ज्ञातं करणं भवति इति अस्तु एवं रीत्या ज्ञानत्वावच्छिन्नं करणं न तैः अपि अभिप्रेतं लिङ्गज्ञानस्य कारणत्वमेव किन्तु एवं रीत्या व्यवहारः अस्ति ग्रन्थेषु यतः असकृत अन्यत्र कुत्रचित् ज्ञानं करणं भवति इति उक्तं तैः मूले एव अस्ति उभयमपि अस्ति लभ्यते उपलभ्यते ज्ञाताज्ञातकरण सत्यम् एवम् अस्तु ज्ञानत्वावच्छिन्न इदं तु अत्र तु विप्रतिपत्तिः नास्ति किल परोक्षत्वावच्छिन्नं प्रति ज्ञानत्वावच्छिन्नं करणम् अपरोक्षत्वावच्छिन्नं प्रति अज्ञात वस्तुनिष्ठधर्मावच्छिन्नं करणं इति वक्तव्यम् इत्येवं रीत्या तत्र व्यवस्था कृता तस्मात् कारणात् अत्र अतिरिक्तं किञ्चित् प्रमाणं नाङ्गीकरणीयम् अत्र मया दृष्टमस्ति एकजातीयत्वे ज्ञाताज्ञातकरणजन्यत्व अनुपत्तेः एकजातीयत्वे ज्ञाताज्ञातकरणकत्व अनुपपत्तेः इत्यस्ति एवं तथा च एवं रीत्या तत्र प्रथमहेतुना अपरोक्षत्वेन हेतुना तत्र च इन्द्रियकरणकत्वं सिद्ध्यति इत्युक्तम् ततः परं द्वितीयः हेतुः उक्तः इन्द्रियस्यानुपक्षयात् अत्र च महान् विचारः एतैः कृतः तत्र च अनुमानम् एवं भवति अभावप्रत्ययः घटाद्यभावप्रत्ययः इन्द्रियकरणकः कार्यान्तर अनुपक्षीण इन्द्रियानुविधायित्वात् रूपादिप्रत्ययवत् इति अनुमानं भवति तर्हि कार्यान्तर अनुपक्षीणेन इन्द्रियेण अयं प्रत्ययः जायते इत्यतः भावप्रत्ययः जायते इत्यतः अस्य इन्द्रियकरणकत्वं स्वीकरणीयम् इत्याशयः अत्र च इदानीम् एते प्रश्नाः अथवा एताः कोटयः सम्भवन्ति किमिति चेत् इन्द्रियाणाम् उपक्षयः कुत्र कुत्र भवितुमर्हति इति विचारः क्रियते इन्द्रियाणाम् उपक्षयः अधिकरणस्य ग्रहणे स्यात् अथवा प्रतियोगिग्रहणे एवं कुत्रचित् अन्यस्य प्रतियोगिग्रहणे इति मास्तु अधिकरणस्य ग्रहणे स्यात् अथवा अन्यस्य वस्तुनः ग्रहणे स्यात् अथवा योग्यत्वस्य ग्रहणे स्यात् योग्यानुपलब्धिः इत्यत्र योग्यत्वं यत् प्रविष्टमस्ति तस्य ग्रहणे वा स्यात् इति एवं रीत्या इन्द्रियाणाम् उपक्षयः तत्र प्राप्तः न भवति इत्युच्यते प्रथमतः अधिकरणग्रहणे इन्द्रियाणाम् उपक्षयः स्यात् इति प्रथमः पक्षः तत्र उच्यते यदि तत्र अधिकरणग्रहणमेव इन्द्रियेण क्रियते अभावविषयकग्रहस्तु इन्द्रियेण न सम्पाद्यते इति यदि उच्यते तर्हि त्वगिन्द्रियेण घटादौ रूपाभावप्रतीति प्रसङ्गः यतः त्वगिन्द्रियेण अधिकरणग्रहणं तु भवत्येव अधिकरणस्य घटादेः ग्रहणं तु भवत्येव यदा रूपस्य स्मरणं नाम यस्य अभावः तत्र विषयीक्रियते यस्य रूपस्य अभावः तत्र विषयीक्रियते श्यामरूपाभावः विषयीक्रियते इत्युक्ते श्यामरूपस्य स्मरणमस्ति चेत् अधिकरणेन सह इन्द्रियसम्बन्धः अस्ति चेत् तावता घटः श्यामरूपाभाववान् इति प्रत्यक्षप्रसङ्गः तस्मात् कारणात् एवं स्पार्शनप्रत्यक्षप्रसङ्गः इदं तु अनिष्टं तस्मात् कारणात् अधिकरणग्रहणे इन्द्रियस्य उपक्षयो भवति इति वक्तुं न शक्यते इत्याशयः तर्हि एवं स्वीकरणीयं स्यात्
तत्र यः अभावविषयकप्रत्ययस्य प्रत्यक्षत्वं स्वीकरोति तेन अवश्यम् इदं वक्तव्यमस्ति प्रतियोगिग्राहक इन्द्रियग्राह्यत्वमेव अभावप्रत्ययस्य इति, न तु अधिकरणग्राहक इन्द्रियग्राह्यत्वम्। अधिकरणग्राहक इन्द्रियग्राह्यत्वम् अभावप्रत्ययस्य स्वीक्रियते चेत् पुनः अयं दोषः अस्ति एव तेषां पक्षे। तस्मात् कारणात् प्रतियोगिग्राहक इन्द्रियग्राह्यत्वमेव अभावप्रत्ययस्य स्वीकरणीयम् इति अवश्यं स्वीकरणीयम्। तत्र तु इदानीं सर्वोपि किमपि संसर्गाभावस्य इति स्वीकरणं पूर्वपक्षः किल। तथा च प्रतियोगिग्राहक इन्द्रियग्राह्यत्वम् अवश्यं स्वीकरणीयम्, अन्यत्र तु स्वीकरणीयमेव, अन्योन्यभाव भिन्नस्थलेषु अवश्यं स्वीकरणीयमेव। अतः इदानीं प्रतियोगिग्राहक इन्द्रियग्राह्यत्वम् अवश्यं स्वीकरणीयं। तर्हि अस्माभिरपि तथैव स्वीक्रियते। प्रतियोगिग्राहक इन्द्रियग्राह्यत्वं तथा न स्वीक्रियते, इत्युक्ते प्रतियोगिग्राहक इन्द्रियसहकारेण अनुपलब्धिः अभावं ग्राहयति इति स्वीकरोति। ग्राहयति, अभावग्रहं जनयति, अभावं गृह्णाति। अस्तु, अभावं प्रमाणविषये गृह्णाति इति प्रयोगः अस्ति। अस्तु, तथा च इदानीं किं जातं, प्रतियोगिग्राहक इन्द्रियसहकारेण अनुपलब्धिः तादृश अभावविषयकप्रत्यक्षं जनयति इत्यर्थः लब्धः। तावता इदानीं त्वाचप्रत्यक्षं यद् आपादितमासीत् तत् न भवति, प्रतियोगिग्रहणं नास्ति इत्यतः, तस्य इन्द्रियस्य प्रतियोगिग्राहकत्वं नास्ति इत्यतः इति एवं रीत्या दोषः वारितः। एवं दोषवारणेपि तत्र किमुच्यते इत्युक्ते अन्यत् किञ्चित् स्थलं स्वीकृत्य तत्र इदमपि भवता वक्तुं न शक्यते इति खण्डनं करणीयमस्ति। तत्र किमुच्यते इत्युक्ते यदि एवं स्वीक्रियते नाम अधिकरण, इदानीम् एतदपि वक्तव्यं तैः, अधिकरणग्रहणे एव इन्द्रियाणाम् उपक्षयः इति अवश्यं स्वीकरणीयमेव भवति। तर्हि यदि अंधकारे, महांधकारे प्रसारितहस्तस्य पुरुषस्य तादृश प्रतियोगी परामर्शः यदा भवति तदानीं तत्र अभावप्रत्यक्षम् अनुभवसिद्धम्, अभावप्रत्यक्षं तस्य भवति इत्यनुभवसिद्धं यदि प्रतियोगी नोपलभ्यते तदानीं एवं सत्यम्, अंधकारे त्वाचप्रत्यक्षं भवत्येव किल, त्वाचप्रत्यक्षम्, अतः एव प्रसारितहस्तस्य इत्युक्तं, पुरुषस्य त्वाचप्रत्यक्षं भवत्येव, किन्तु न स्यात्, किन्तु न स्यात्। किमर्थम् इत्युक्ते तन्मध्ये अस्तु, तस्य तादृश अभावप्रत्यक्षं न स्यात्। किमर्थम् इत्युक्ते अधिकरणग्रहणम् इति किमपि नास्ति, इन्द्रियाणाम् अन्यत्र उपक्षयः नास्त्येव, नास्त्येव इत्यतः तत्र अभावविषयकं प्रत्यक्षं न स्यात्। तस्मात् कारणात् अधिकरणग्रहणे इन्द्रियाणाम् उपक्षयः इति वक्तुं न शक्यते। न न यस्य न न तत्र किमस्ति इत्युक्ते किमपि अधिकरणमस्ति चेत् न न इदानीम् आकाशे क्रियते इत्येव स्थितिरस्ति। किमर्थम् इत्युक्ते तत्र इदानीं किमपि नास्ति, किमपि नास्ति इत्युक्ते सः किमपि न स्पृशति, अन्यत् भूतलं वा अन्यत् किमपि न स्पृशति। एवं हस्तस्य प्रसारणं करोति अस्ति वा इति, तदानीं प्रतियोगिनः स्मरणमस्ति, तदानीं तु अभावप्रत्यक्षं भवति। यदि न लभ्यते तर्हि नास्ति इति सः चिन्तयति, नास्ति इति चिन्तयति, तर्हि तदानीं तत्र कस्यापि ग्रहणं नास्ति, अधिकरणस्य वा अन्यस्य वा तेन इन्द्रियेण ग्रहणं नैव भवति इति उच्यते। तदानीं तत्र व्याख्याने एव उक्तं, तत्र यदि तत्र आकाशस्य प्रत्यक्षं स्वीक्रियते, यदि तत्र आकाशस्य प्रत्यक्षं स्वीक्रियते तर्हि अन्यत्र ग्रहणे अस्तु प्रदेशः इति वा भवतु, तर्हि दोषान्तरमुच्यते इति रीत्या दोषान्तरं तैः अभिहितम्।
अस्तु तदेव अत एव तैः किमुक्तम् अन्यत् किञ्चित् अतः एवं रीत्या अस्वारस्यमस्ति इति कृत्वा तैः दूषणान्तरं तत्र प्रदर्शितमस्ति अस्वारस्यं वक्तव्यं नास्ति मम अस्मिन् प्रदेशे देवदत्तादयः सन्ति वा इति प्रश्नः जातः एषः तं प्रदेशं गतवान् संस्कोष्ठं गतवान् देवदत्तः अस्ति चेत् भूतले न एवम् उपलभ्यते आकाशे तस्य अभावं इति एवं रीत्या तत्र व्याख्याने तथा अस्ति आकाशस्य ग्रहणं क्वचित् स्यात् इन्द्रियेण तत्र पक्षान्तरे तत्र तु एवं रीत्या तत्र एवं वर्तते अतः अस्वारस्यमस्ति इति कृत्वा पक्षान्तरम् इदानीम् उच्यते किमित्युक्ते एकविषये तु भूतलमेव भवेत् परन्तु ग्रन्थे एतैः उक्तरीत्या वर्तते एव अनुवादः कृतः एतैः कारणत्वेव तथापि वस्त्वन्तरग्रह एव तस्य उपयोगः इति चेत् न तस्य तं प्रति अकारणत्वात् तदुपरि कारणत्वेव महान्धकारे करस्पर्शेन करपरामर्शेन स्पर्शवद्रव्याभावं न प्रतीयात् इत्यस्ति महान्धकारे करपरामर्शेन स्पर्शवद्रव्याभावं न प्रतीयात् प्रतीयाच्च पुरो विस्फारिताक्षः पृष्ठलग्नस्य अश्यामत्वम् सत्यं तत्र तन्मध्ये कश्चन अन्यः विचारः आसीत् ततः प्राक् कश्चन अन्यः विचारः आसीत् इदानीं किं जातम् इत्युक्ते अधिकरणग्रहणेन इन्द्रियाणाम् उपक्षयः भवति इति पक्षः आगतः तदानीं किमुच्यते इत्युक्ते मध्ये अन्या काचन कोटिः अस्ति किमिति चेत् तर्हि वायौ रूपाभावप्रत्ययः न स्यात् इति यतः चक्षुरिन्द्रियस्य अधिकरणग्रहणे उपक्षयः वक्तुं न शक्यते तस्मात् कारणात् रूपाभावग्रहः तत्र न स्यात् इति एवं रीत्या आपादनं कृत्वा तर्हि तत्र इदानीं किं वदति पूर्वपक्षी इति चेत् वायोः ग्रहणं मास्तु चक्षुरिन्द्रियेण वायोः ग्रहणं न भवति इति स्वीकुर्मः किन्तु वायुना सह सम्बन्धस्तु भवति किल संयोगस्तु उपपादयितुं शक्यते किल इत्युक्तं वायुना सह संयोगस्तु भवितुमर्हति तर्हि अधिकरणसम्बन्धः तत्र भवत्येव इन्द्रियेण अधिकरणेन सह सम्बन्ध इन्द्रियस्य अधिकरणेन सह सम्बन्धः भवति तावदैव इन्द्रियाणाम् उपक्षयः सम्बन्धमात्र उपक्षयः इति यदि उच्यते तर्हि सर्वत्र एवमेव स्यात् रूपादीनामपि इन्द्रियेण ग्रहणं न स्यात् इत्युक्त्वा अनन्तरम् एषा कोटिः आगता तर्हि तथा मास्तु वायुना सह सम्बन्धः यः अस्ति तेन इन्द्रियाणाम् उपक्षयः इति मास्तु तत्र यद् वस्त्वन्तरमस्ति तस्य ग्रहणेन उपक्षयः इति भवतु आदौ वायुना सह सम्बन्धः तेनैव इन्द्रियाणाम् उपक्षयः इति पक्षः अनन्तरं तत्र यद् वस्त्वन्तरमस्ति इदानीम् अधिकरणग्रहणे इन्द्रियाणाम् उपक्षयः इति पक्षः गतः तर्हि वस्त्वन्तरग्रहणे इन्द्रियाणाम् उपक्षयः इति पक्षः आगतः तदानीम् अयम् आक्षेपः तर्हि महान्धकारे इत्यादिना उक्तं तर्हि यदि एवम् अत्र अस्वारस्यं तर्हि पुरतः विस्फारितनेत्रः पृष्ठलग्नं पृष्ठदेशे विद्यमाने घटे श्यामरूपाभावं गृह्णीयात् इति एवं रीत्या तत्र यतः इदानीं विस्फारितनेत्रः इत्युक्तत्वात् इन्द्रियस्य केनचित् वस्तुना सह सम्बन्धस्तु अस्ति एव नाम कस्यचित् उदासीनस्य वस्तुनः ग्रहणमस्ति एव प्रतियोगिस्मरणादिकमस्ति तर्हि पृष्ठदेशे विद्यमाने घटे रूपाभावं प्रतीयात् इत्येवं रीत्या तत्र आक्षेपः कृतः अत्र तु युज्यते अस्वारस्यं नास्ति इति भवदुक्ते कुत्रापि अस्वारस्यं इत्थं तत्र उदासीनग्रहणे उपरि वदतु समयः नास्ति भवान् सम्पूर्णश्लोकं वक्ष्यति वा अत्र विचारं कृत्वा अन्ते हेतुद्वयम् उक्त्वा समापयामि तावदेव अत्रैव एवं रीत्या तत्र इन्द्रियाणाम् उदासीनग्रहणे उपक्षयः अपि वक्तुं न शक्यते तदानीं पुनः सः पूर्वपक्षे एवं पृच्छति न भोः एवं स्वीकुर्मः इदानीं ऋजुभावः आर्जवम् अपेक्षते अभावस्य आर्जवम् अपेक्षते इति आर्जवशब्दः प्रयुक्तः इत्युक्ते
व्याख्याकारैः एवम् उक्तं तत्र सान्निध्यम् अपेक्षते, विषयस्य सान्निध्यं, इन्द्रियसान्निध्यम् अपेक्षते, एवं ऋजुभावः अपेक्षते इति। यतः इदानीं पृष्ठदेशे विद्यमाने घटे श्यामाभावं यदि तत्र श्यामाभावप्रत्यक्षं यदि आपाद्यते तर्हि इदं न भवति किल, ऋजुभाव इन्द्रियऋजुभावः न भवति तत्र। तस्मात् कारणात् एवं रीत्या सान्निध्यम् अपेक्षते, विषयसान्निध्यम् अपेक्षते इति यदि उच्यते तर्हि एवमपि वक्तुं न शक्यते। किमर्थम् इत्युक्ते तत्र कुत्रचित् किं भित्तिः वर्तते, तन्मध्ये किञ्चित् रन्ध्रमस्ति, तत्र हस्तप्रसारणं करोति, हस्तप्रसारणं कृत्वा तत्र किञ्चित् स्पृशति, तत्र रूपाभावस्य प्रत्यक्षं स्यात्। इदानीं किमस्ति इत्युक्ते उदासीनस्य ग्रहणे इन्द्रियस्य उपक्षयः इति पक्षः अस्ति, आर्जवमपि अस्ति, व्यवधानम् अन्यत् अस्ति, आर्जवमपि अस्ति। नाम अभावप्रत्यक्षं प्रति यद्यत् कारणं पूर्वं स्वीकृतमस्ति तत्सर्वम् अत्र उपपद्यते। तस्मात् कारणात् अत्र इदानीम् अन्यत्र भित्त्या अन्तरितस्य घटस्य अथवा घटे विद्यमानस्य रूपस्य रूपाभावस्य प्रत्यक्षप्रसङ्गः। तस्मात् कारणात् इदमपि वक्तुं न शक्यते। अतः इदानीम् अनुपलब्धिः अप्रतिबद्धमिति, प्रतिबन्धकाभावः नास्ति। भित्तेः अन्तः रन्ध्रमस्ति, मध्ये रन्ध्रं, रन्ध्रद्वारा अयं तु हस्तं प्रसारितवान्, तत्र तु प्रतिबन्धकः अस्ति। इदानीं नास्ति आचार्यः, इदानीं चाक्षुषप्रत्ययः आपादनीयः अस्ति, रूपाभावस्य चाक्षुषप्रत्ययः आपादनीयः अस्ति, तर्हि तत्र प्रतिबन्धकं वक्तुं शक्यते। तदस्त्येव प्रतियोगिग्राहक। इदानीं चाक्षुषाभावः एव आपाद्यते, सत्यं, किन्तु चाक्षुषप्रत्यक्षाभावः एव आपाद्यते, चाक्षुषप्रत्यक्षमेव आपाद्यते, अभावविषयकं चाक्षुषप्रत्यक्षमेव आपाद्यते। किमस्ति चक्षुः कुत्र उपक्षीणम् इदानीं? उदासीनग्रहणे, भित्तिग्रहणे। अतः इदानीं प्रतिबन्धकमपि वक्तुं न शक्यते। प्रतिबन्धकं भित्तिः गृह्यते किल, गृह्यते एव किल, तत् न भवति इति खण्डितं, तत् न भवति इति वायोरूपाभावस्य प्रत्यक्षं न स्यात् इति कृत्वा सः पक्षः गतः। अधिकरणग्रहणेनैव उपक्षयः इति नास्ति। इदानीम् उदासीनग्रहणे इति पक्षः आगतः, उदासीनस्य ग्रहणं तु भवत्येव। तस्मात् कारणात् अयम् आक्षेपः युज्यते। अतः उदासीनग्रहणे इति पक्षः अपि अयुक्तः इत्येवं रीत्या तत्र तर्हि एवं भवतु, योग्यानुपलब्धिः तत्र प्रमाणम् इत्युच्यते। तत्र अनुपलब्धौ यद् योग्यत्वं वर्तते, प्रतीयते, तद्ग्रहणे एव इन्द्रियाणाम् उपक्षयः इति स्वीकुर्मः। एवं योग्यत्वं नाम किम् इति चेत् प्रतियोगी ग्राहक सामग्री साकल्यम् इत्युच्यते। प्रतियोगी ग्राहक सामग्री साकल्यम् इदमेव योग्यत्वं। किन्निष्ठम्? अभावनिष्ठमेव, उपलब्ध्यभावनिष्ठं योग्यत्वम्। उपलब्ध्यभावनिष्ठम् अनुपलब्धावेव योग्यत्वम् इति विशेषणम्। तथा उच्यते। अत्र तु अभावे उच्यते वा इति संशयः। विषये यः अभावः न, किन्तु अत्र योग्यानुपलब्धिः इति किल अस्ति। तत्र तु सर्वैरपि योग्या अनुपलब्धिः इति उच्यते। एवं तर्हि अनुपलब्धावेव योग्यत्वं वक्तव्यं। तद् नवीनग्रन्थेषु अत्रापि तथैव अस्ति, अत्रापि तथैव अस्ति किल, अनुपलब्धावेव योग्यानुपलब्धिः इत्येव अस्ति।
आदवेव स्तवतारम्भेव इदानीं योग्यत्वं तत्र अपेक्षते इत्यादिकम् उक्तं। योग्यत्वं तु वस्तु प्रतियोगिनः योग्यत्वं योग्यस्य प्रतियोगिनः उपलब्धेरभावः तदपि अस्ति, तदानीमेव योग्यत्वम् अत्र उपपादयितुं शक्यते, तदपि अस्ति। सत्यं व्याख्यानं तावत् अनुपलब्धिनिष्ठं योग्यत्वम् इति रीत्या वर्तते सर्वत्र, किन्तु प्राचीनास्तावत् प्रतियोगिनः एव योग्यत्वं तु अर्थस्तु एक एव सत्यं तदेव तत्र आनयन्ति इति मम भाति। किन्तु आदावपि योग्यानुपलब्धिः करणमिति स्थापितं स्तबकारम्भे। सत्यं योग्यानुपलब्धिः इति कदा स्थापयितुं शक्यते इत्युक्ते अनुपलब्धिः इत्यत्र कुत्रचित् योग्यत्वस्य प्रवेशः करणीयः, तदानीं सत्यं सत्यं पश्यन्तु पश्यन्तु मया उक्तं किल मम कश्चन अभिप्रायः अत्र वर्तते। अत्र योग्यता शब्देन किम् उच्यते? योग्यता शब्देन प्रमेयनिष्ठा योग्यता विवक्षिता इति भाति। तदितर सामग्री साकल्यैः अनुपलभ्यमानस्य अभावो निश्चीयते। तदितर सामग्री साकल्यैः अनुपलभ्यमानस्य घटस्य अभावो निश्चीयते। तदेव इदानीं योग्यत्वम् एवं तदेव इदानीं कस्य अभावः? अनुपलभ्यमानस्य अभावे एवं एवं वा? तथा अर्थात् न मम न दृष्टः वर्तते। एवम् उपलब्ध्यभावे किल, यतः इदानीं किम् उक्तं भवति? प्रतियोगीतर उत्तयारीत्या प्रतियोगीतर प्रतियोगी ग्राहक सामग्री साकल्यमित्येव भवति। सामग्री साकल्य तदितर सामग्री साकल्ये साकल्यैः अनुपलभ्यमानस्य अभावो निश्चीयते इति अस्ति। व्याख्याने तु योग्यता अनुपलब्धौ निवेशिता, परन्तु तदितर सामग्री साकल्ये सति अनुपलभ्यमानः यः पदार्थः तदभावः गृह्यते इत्युक्तौ यथाश्रुतार्थः कः? यथाश्रुतार्थः प्रमेयविशेषणतया भवति इति मम भाति। यथाश्रुतार्थः योग्यादृष्टिः तत्र तु अनुपलब्धा एव अस्ति किल। तत्र तु योग्यादृष्टिः कुतः प्रतिबन्धि कुतस्तरा एवमस्ति किल। तत्र तु योग्यादि प्रतियोगिनी निवेशितं योग्यस्य अदृष्टिः इत्येव। तत्र योग्यादृष्टिः इत्यत्र परमात्मनः अयोग्यता इत्येव पङ्क्तिरस्ति। परात्मा तु कथं परस्य अयोग्यः इत्येव भाष्य। इदम् अवश्यं वर्णनीयमेव। प्रतियोगिनः अयोग्यत्वं प्रत्यक्ष अत्र इदानीं विषयः कः? अर्थे भेदः कोऽपि नास्ति सर्वेषां, परन्तु ये ग्रन्थकाराणां दिनकरीये कथमस्ति? दिनकरीये योग्यस्य अनुपलब्धिः इत्येव लिखितमस्ति। यत्र तत्सर्वं भवतु प्रतियोगी प्रसञ्जन प्रसञ्जित प्रतियोगिकत्वम् अभावे दीपिकायाम् अस्ति, अत्रापि अस्ति, मुक्तावल्याम् अपि अस्ति। तत्र तु न स्वीक्रियते इति मया नोच्यते। ग्रन्थपङ्क्तेर्रीतिः का इति तु किञ्चित् चिन्तनीयमिति। दिनकरीयेपि योग्यस्य अनुपलब्धिः इत्येव अस्ति। योग्यप्रतियोगिक अभावे अयोग्यप्रतियोगिक अभावे इति तु विभज्य तत्र उक्तम्। अस्तु, अतः अस्तु, इदानीम् अत्र उक्तया रीत्या योग्यत्वम् अनुपलब्धावेव विशेषणं। तदानीं तु एतादृश प्रतियोगीतर प्रतियोगी ग्राहक सामग्री साकल्यम् इदमेव तत्र योग्यत्वम् इति वक्तव्यम्। एतादृश योग्यत्वस्य ग्रहणे योग्यत्वस्य ग्रहस्तु अपेक्षते एव। तस्मात् कारणात् योग्यत्वस्य ग्रहणे इन्द्रियाणाम् उपक्षयः इति तृतीयः पक्षः। योग्यानुपलब्धिः इत्यत्र कर्मधारयः एव स्वीक्रियते। तथा च
अन्तर्भवन्ति सामग्री साकल्यम् इति उक्तं अधिकरणेन सह सम्बन्धः अपेक्षते इदानीं चाक्षुषादिप्रतीतिः सर्वम् अपेक्षते अधिकरणेन सह आलोकसंयोगः इत्यादिकम् अपेक्षते इदं सर्वम् अपेक्षते प्रतियोगी तद्व्याप्य इतर एवं सकलसामग्री तानि सर्वाणि अत्र तत्र दिनकरीये आरम्भे प्रतियोगी सत्व व्यापक अनुपलब्धिकत्वम् उपलब्ध्यभावः अनुपलब्धिः इत्यत्र अनुपलब्धिः इत्यत्र उपलब्धौ तदधिकरणक आपत्ति योग्यत्वं तदधिकरणक आपत्ति योग्यत्वं च प्रतियोगी सत्व व्यापक आपत्तिकत्वं वा किमपि अस्ति तदेव तत्र विवक्षितं तत्र प्रतियोगिनः प्रतियोगी तद्व्याप्येतराणि तथा च इदानीम् एतादृश योग्यत्वस्य ग्रहणे इन्द्रियाणाम् उपक्षयः तत्र एवं यदि उच्यते तर्हि योग्यत्वस्य ग्रहणं नाम सामग्री साकल्यस्य ग्रहणं प्रतियोगीतर प्रतियोगी ग्राहक सामग्री साकल्यस्य ग्रहणं नाम तत्र एताः सामग्र्यः सन्ति इति ग्रहणं तत्र अधिकरणस्यापि अन्तर्भावः स्यात् अधिकरणस्य अन्तर्भावः न स्याद्वा इदं मन्ये शास्त्रदीपिकायां योग्यानुपलब्धिः इत्यत्र अनुपलब्धिर्ज्ञाता कारणं वा अज्ञाता कारणं वा इति विचारे कस्मिन् अंशे ज्ञानमपि कस्मिंश्चित् अंशे ज्ञानम् अपेक्षते कस्मिंश्चित् अंशे अज्ञातत्वमेव अभावांशे अज्ञातत्वमेव योग्यतांशे ज्ञानम् अपेक्षितम् इत्यस्ति योग्यताया ज्ञानम् अपेक्षितम् इत्युक्तौ कुत्र ग्रन्थे तथा अस्ति इत्युक्तौ शास्त्रदीपिकायाम् अस्ति एतदेव अनुदितमस्ति यतैः एवं प्रतियोगिसत्वनिष्ठ व्याप्यता निरूपकत्व कुत्र तदन्यत् इदं तावत् शास्त्रदीपिकायाम् अनुपलब्धिप्रमाणनिरूपणकाले इदम् उक्तमस्ति योग्यत्वज्ञानम् अपेक्षितम् अनुपलब्धिस्वरूपसती कारणं करणं अस्तु एवं रीत्या तत्र योग्यत्वग्रहणे इन्द्रियाणाम् उपक्षयः इति पक्षः तत्र समयः जातः अस्माभिः निमेषद्वयाभ्यन्तरे विषयद्वयम् उक्त्वा समापयामः तत्र सामग्री साकल्यं नाम सामग्र्यपेक्षया अतिरिक्तः पदार्थः न भवति सामग्र्यपेक्षया अतिरिक्तः पदार्थः न भवति इत्यतः किं वक्तव्यमिति चेत् इन्द्रियस्य स्व उपक्षयः वक्तुं न शक्यते इति वक्तव्यमस्ति कथम् इति चेत् एवम् एकं तत्र समाधानम् एकम् उक्तमस्ति एतैः किमिति चेत् तत्र सामग्री साकल्यम् इति यदुक्तं तत्र सामग्री मध्ये सन्निकर्षादिकमपि अन्तर्भूतमस्ति सामग्री मध्ये सन्निकर्षः प्रविष्टः तर्हि सन्निकर्षोत्पत्त्या यदा इन्द्रियाणाम् उपक्षयः स्वीक्रियते तर्हि कस्यापि ग्रहणं न स्यात् इन्द्रियेण तदपेक्षया एवं वदन्तु निर्विकल्पकमस्ति किल निर्विकल्पकेन उपक्षीणं भवति इति कृत्वा सविकल्पकं प्रत्यक्षं न स्यात् समाधानं किन्तु तैः एतदेव उक्तमस्ति सन्निकर्षेणापि इन्द्रियाणाम् उपक्षयः स्यात् इति एतैः व्याख्याने कृतमस्ति वा अत्र मूले एव मूले सन्निकर्षेणापि न प्रविष्ट तैः तथा किमपि न उक्तं केवलम् एतत् योग्यत्वस्य ग्रहणेन उपक्षयः मया तथा नास्ति पूर्वमपि मया एकं वाक्यम् उक्तं किल ह्यः तां विना तत्र शब्दध्वंसस्य प्रत्यक्षविषये यस्य यावती ग्रहणसामग्री
सा यत्र कुत्रचित् देशे काले वा निरूप्यते तं विना तत् तं न प्रतियोगिनं विना इति तावदेव एतैः अत्र विवक्षितं इति कृत्वा गच्छामः परन्तु एतैरेव ग्रन्थकारैः निर्विकल्पकविषये उपक्षीणता आक्षिप्ता वर्तते तृतीयस्तबके एव अन्ते अन्ते अस्ति तत्र निर्विकल्पकम् इत्युक्ते तत्र एवं विचारः प्राप्तः अभावस्य प्रत्यक्षं यदि स्वीक्रियते तर्हि तस्य निर्विकल्पकं न स्यात् इत्युक्तं लघ्विषयेण तत्र एवमस्ति विचारः एवमस्ति अभावविषयकं नाम इन्द्रियव्यापारेण यद्यत् सविकल्पकं जायते तत्सर्वं निर्विकल्पकपूर्वकम् इत्येव वक्तव्यं तर्हि अभावविषयकं यदि प्रत्यक्षम् उच्यते व्यापाराव्यवधानतः इति पङ्क्तिव्याख्याने तर्हि निर्विकल्पकेन सविकल्पकं व्यवहितं भवति इति प्रत्यक्षं न स्यात् इति पूर्वपक्षं कृत्वा न सविकल्पकं प्रत्यक्षमेव तर्हि अनुमितिरपि प्रत्यक्षं कुतः न भवति इति प्रश्नं विधाय कियती सीमा इति पङ्क्तिरस्ति चेत् इन्द्रियसन्निकर्षः यावत्पर्यन्तम् अनुवर्तते तावत्पर्यन्तं प्रत्यक्षत्व व्यवहारः इति सविकल्पकस्थलेपि इन्द्रियसन्निकर्षः पूर्ववर्ती वर्तते अनुमितौ तु तथा नास्ति अवच्छेदग्रहद्रव्यादित्यत्र अयं विचारः कृतः अवच्छेदग्रहद्रव्ये सिद्धसाधनम् इत्यत्र अवच्छेदग्रहद्रव्ये सिद्धसाधनम् अप्राप्तेः अवच्छेदग्रहद्रव्ये सिद्धसाधनम् अस्तु अन्तिमश्लोकः तत्र अयं विचारः उक्तः तर्हि अभावप्रत्यक्षं यत्र भवति तत्र अभावस्य निर्विकल्पकं न स्यात् निर्विकल्पकपूर्वकत्वम् अभावविषयप्रत्यक्षस्य न स्यात् इत्युक्त्वा अभावप्रत्यक्षम् अवश्यं प्रतियोगिविषयकं भवत्येव अतः तत्र अभावस्य निर्विकल्पकत्वम् इति न अभावविषयकम् अवच्छेदग्रहद्रव्यात् अद्रव्ये सिद्धसाधनम् अभावः प्रतियोगिनं विनैव भासते चेत् प्रतियोगिनं विना भासते वा इति पृष्टं न अवच्छेदग्रहद्रव्य अवच्छेदो नाम विशेषणग्रहणम् अवश्यं भवति अद्रव्ये तथा नास्ति इत्युक्तौ सिद्धसाधनं साक्षादेव अभावः गृह्यताम् इन्द्रियेण गृह्यताम् अस्माकं मते अनुभूतिर्नास्ति इति उक्तं तर्हि ततः परं प्रश्नः आगतः तर्हि कः सम्बन्धः इति सः एकः विषयः अस्ति कः सम्बन्धः इत्यस्ति तदुक्त्वा कः सम्बन्धः तर्हि अभावेन सह इति तत्रैव अग्रे अस्ति तदानीं क्लुप्तः सम्बन्धः स्वरूपसम्बन्धः एव भवतु इत्युक्तं विशेषणता तदेव प्राप्तेः इति उपरिष्टात् प्राप्तेः इत्यस्ति अतः सम्बन्धोऽप्यस्ति इन्द्रियसम्बन्धोऽपि उपादयितुं शक्यते इत्यस्मात् कारणात् अभावविषयकं प्रत्यक्षम् अवश्यं स्वीकरणीयम् इति अनन्तरम् अज्ञातकरणत्वाच्चेत्यनेन अभावप्रत्ययः इन्द्रियकरणकः अज्ञातकरणकत्वात् इति तृतीयः हेतुः चतुर्थः हेतुः भावावेशाच्च चेतसः इति अत्र तावत् करणान्तरसहकृत मनोजन्यत्वेन हेतुना करणान्तरसहकृतमनोजन्यत्वेन हेतुना प्राप्त्यन्तरेणवस्थानात् न चेदन्योऽपि दुर्घटः करणान्तरसहकृत मनसा अभावप्रत्ययः जायते जन्यः बाह्यविषयक अभावप्रत्ययः भावसहकारी मनः तावत् भावरूपं करणमेव स्वीकृत्य भावकरणकमनोजन्यः सः प्रत्ययः भावकरणविशिष्टमनोजन्यः भावकरणविशिष्टमनोजन्यः मनसा जायते भावमेव करणम् आश्रित्य मनः एवमेव सत्यं सः हेतुः इति मन्ये भावावेशाच्च चेतसः इत्यस्ति चेतः मनः एवं तर्हि भावकरणविशिष्टमनोजन्यत्वात् तस्य प्रत्यक्षत्वं स्वीकरणीयम् इत्येवं रीत्या सः समयं वदति मया इति एतावता चतुर्भिः हेतुभिः एवं रीत्या अभावस्य भवद्भिः अनुपलब्धिः पृथक् प्रमाणमिति सर्वांशेन न खण्डितम् एक एव श्लोकः उक्तः द्वितीयश्लोकः
द्वितीयश्लोके इन्द्रियाणाम् उपक्षयात् इत्यत्र यथा विचारः अस्ति तथा द्वितीयश्लोके नास्ति। सर्वं वक्तुं न शक्यते। यथामति किञ्चित् अस्मिन् स्तबके प्रमालक्षणम् आरब्धं। षट्प्रसङ्गात् ज्ञातता विचारः, षट्प्रसङ्गात् ज्ञानस्य अतीन्द्रियत्वं, षट्प्रसङ्गात् ज्ञाततायाः प्रत्यक्षत्वखण्डनं,